नमः जयाय नमः मंगलाय नमः देव्ये नमः विष्णुवक्षस्थलस्थिताय नमः विष्णुपत्न्ये नमः प्रसन्नाक्षे नमः नारायण समाश्रिताय नमः दारिद्र्य ध्वंसिन्ये नमः सर्वोपद्रववारिण्ये नमः नवदुर्गाय नमः महाकाल्ये नमः ब्रह्मा विष्णु शिवात्मिकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्यै नमो नमः। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। नानाविध परिमलपत्र पुष्पाक्षतां समर्पयामि। धूपदीपा अनन्तरं शुद्धानाथमनीयं समर्पयामि। ఎర్రది బంది ఎర్రది బంది బెల్లేయమంటారా బెల్లేయాలి